त्वमेव सर्वं मम देव देव जनेन शीतलीकरणं पुष्पैः देवताभिवन्दनं हस्ताभ्यामानुबन्धनं आरातिक्रियाकरणं हस्तप्रक्षालनं मन्त्रपुष्पाञ्जलिः ॐ जनेन जन्मय जन्त देवास्तानि धर्माणि प्रथम न्यासन्नादेहनागं महिमा सजन्तश्च पूर्वे साध्याः सन्ति देवाः करजल जय जय करुणाब्धे श्री महादेव शम्भो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनेन यथाज्ञानेन यथा लब्धोपचारैः पूजन पूर्वक पंचामृत अभिषेक कर्मणाख्येन तेन श्री काशी विश्वेश्वर धाम सदाशिवादिदेवताः सांगाः सपरिवाराः सायुधाः सशक्तिकाः सवाहनाः सकलाः प्रियन्तां नमः मन्त्राथा जपला सन्तो पुरुला सन्तु मनोरथाः शत्रूणां बुद्धिनाशोऽस्तु मित्राणां हृदयस्तव नमः पार्वती पतये हर